हरि ओम श्री गुरुभ्यो नमः। श्रीमद् वाल्मीकि रामायणं बालकाण्डं प्रथम सर्ग श्लोकങ്ങൾ 1 മുതൽ तपस्वाध्याय निरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवं कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढप्रदा चारित्रेण च को युक्तः सर्वभूतेषु कोकिदः विद्वान्धः क समर्थश्च कश्चैक प्रियदर्शनः आत्मवान् कोजितक्रोधो द्युतिमान् को नः सूयकः कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे एतदिच्छाम्यहं श्रोतुं परं कौतूहलं हि मे महर्षे त्वं समर्थोऽसि ज्ञातुमेवं विधं नरं श्रुत्वा चैतत्रिलोकज्ञो वाल्मीकिर्नारदो वजा श्रूयतामिति चामन्त्र्य प्रहृष्टो वाक्यमब्रवीत् बहवो दुर्लभाश्चैव ये त्वया कीर्तिदा गुणाः मुने वक्ष्याम्यहं बुद्ध्वा तैरुक्तः श्रूयतां नराम् इक्ष्वाकुवंशप्रभवो रामो नाम जनिःसृता नियतात्मा महावीर्यो द्युतिमान् धृतिमान् वशी बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हण विपुलांसो महाबाहुः कम्बुग्रीवो महाहनो महोरस्को महेश्वासो गूढजक्रूररिन्दमा आजानुबाहु सुशिराः सुललाडः सुविक्रम समः समविभक्ताङ्ग स्निग्धवर्णप्रदापवान् पीनवक्षा विशालाक्षो लक्ष्मीवान् शुभलक्षणा धर्मज्ञः सत्यसन्धश्च प्रजानां च हितेरद यशस्वी ज्ञानसम्पन्न शुचिर्वश्य समाधिमान् प्रजापतिः समश्रीमान् धातारिपुनिषूदन रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेदवेदाङ्गतत्त्वज्ञो धनुर्वेदे च निष्ठितः सर्वशास्त्रार्थतत्त्वज्ञ स्मृतिवान् प्रतिभानवान् सर्वलोकप्रियः साधुरदीनात्मा विचक्षणा सर्वदाभिगतः सद्भिः समुद्र इव सिन्धुभिः आर्यः सर्वसमश्चैव सदैव प्रियदर्शनः स च सर्वगुणोपेदः कौसल्यानन्दवर्धन समुद्र इव गाम्भीर्ये धैर्येण किमवानिव विष्णुना सदृशो वीर्ये सोमवत्प्रियदर्शन कालाग्निसदृशः क्रोधे क्षमया पृथिवी समः धनदेन समस्त्यागे सत्ये धर्म इवापराम् तमेवं गुणसम्पन्नं रामं सत्यपराक्रमं ज्येष्ठं श्रेष्ठगुणैरुक्तं प्रियं दशरथसुतं प्रकृतीनां हितैरुक्तं प्रकृतिप्रियकाम्यया यौवराज्येन संयुक्तैश्च प्रीत्या महीपति तस्याभिषेकसंभारान् दृष्ट्वा भार्याध कैकेयी पूर्वं दत्तवरा देवी परमेन मया चदा विवासनं च रामस्य भरतस्याभिषेचनं स सत्यवचनाद् राजा धर्मपाशेन संयदा विवासयामास सुतं रामं दशरथः प्रियं स जगामवनं वीरः प्रतिज्ञामनुपालयन् विदुर्वचननिर्देशात् कैकेय्यः प्रियकारणात् तं व्रजन्तं प्रियो भ्राता लक्ष्मणोऽनुजगामः स्नेहात् विनयसम्पन्नः सुमित्रानन्दवर्धनः भ्रातरं दयितो भ्रातुः सौभ्रातृमनुदर्शयन् रामस्य दयिता भार्या नित्यं प्राणसमाहिता जनकस्य कुले जाता देवमायेव निर्मिता सर्वलक्षणसम्पन्ना नारीणामुत्तमा वधूः सीताप्यनुगता रामं शशिनं रोहिणी यथा पौरेरनुगतो दूरं
पित्रा दशरथेन च शृङ्गिवेरपुरे सूदं गङ्गाकूले व्यसर्जयत् मुखमासाद्य धर्मात्मा निषादाधिपतिं प्रियम् गुहेन सहितो रामो लक्ष्मणेन च सीतया तेवनेन वनं गत्वा नदीस्तीर्त्वा बहूदकाः चित्रकूटमनुप्राप्य भरद्वाजस्य शासनात् रम्यमावस्थं कृत्वा रममाणा वने त्रयः देवगन्धर्वसङ्गाशास्तत्र ते न्यवसन् सुगम् चित्रकूटं गदे रामे पुत्रशोकातुरस्तथा राजा दशरथः स्वर्गं जगाम विलवन् सुदं मृत्येदु तस्मिन् भरतो वसिष्ठप्रमुखैर्द्विजैः नियुज्यमानो राज्याय नैच्छद्राज्यं महाबला स जगाम वनं वीरो रामपादप्रसादकः गत्वा तु समहात्मानं रामं सत्यपराक्रमम् अयाचत् भ्रातरं राममार्यभावपुरस्कृतः त्वमेव राजा धर्मज्ञा इति रामं वचो ब्रवीत् रामोऽपि परमोदारक सुमुखः सुमहायशाः नैच्छतत्पितुरादेशात् राज्यं रामो महाबलः पादुके चास्य राज्याय न्यासं दत्त्वा पुनः पुनः निवर्तयामास ततो भरतं भरदाग्रजः सकामनवाप्यैव रामपादावुपस्पृशन् नन्दिग्रामे करोद्राज्यं रामागमनकाङ्क्षया व्यदेतु भरते श्रीमान् सत्यसन्धो जितेन्द्रियः रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्रागमनमेकाग्रो दण्डकान् प्रविवेशः प्रविश्यतु महारण्यं रामो राजीवलोचन विरादं राक्षसं हत्वा शरभङ्गं ददर्शः सुतीक्ष्णं चाप्यगस्त्यं च अगस्त्यभ्रातरं तथा अगस्त्यवचनां चैव जग्राहैन्द्रं शरासनं खड्गं च परमप्रीतस्तूणी चाक्षयः सायकौ वसदस्तस्य रामस्य वने वनचरैः सह ऋषयोऽभ्यागमन् सर्वे पथायासुररक्षसाम् सतेषां प्रतिशुश्राव राक्षसानां तथैव वने प्रतिज्ञातश्च रामेण स्वतः यदि रक्षसां ऋषीणामग्निकल्पानां दण्डकारण्यवासिनां ते तत्रैव वसदा जनस्थाननिवासिनी विरूपिता शूर्पणखा राक्षसी कामरूपिणी ततः शूर्पणखा वाक्यात् उद्युक्तान् सर्वराक्षसान् हरं त्रिशरसं चैव दूषणं चैव राक्षसं निजखानरणे रामस्तेषां चैव पदानुगान् वने तस्मिन् निवसदा जनस्थाननिवासिनां रक्षसां निगतान्यासन् सहस्राणि चतुर्दशां ततो ज्ञातिवतं श्रुत्वा रावणः क्रोधमूर्छिता सहायं वरयामास मारीचं नाम राक्षसम् वार्यमाणः सुबहुशः मारीचेन स रावण न विरोधो बलवता क्षमो रावणतेन ते अनादृत्य तु तद्वाक्यं रावणः कालचोदित जगाम सह मारीच तस्याश्रमपदं तदा तेन मायाविना दूरम् अपवाह्य नृपात्मजौ जहार भार्यां रामस्य गृध्रं हत्वा जडायुषम् गृध्रं च निगदं दृष्ट्वा हृदां श्रुत्वा च मैथिलीं राघवः शोकसन्दप्तो विललापकुलेन्द्रिया ततस्तेनैव शोकेन गृध्रं दत्त्वा जडायुषं मार्गमाणो वने सीतां राक्षसं सन्ददर्शयः कबन्धं नामरूपेण विकृतं घोरदर्शनं तं निहत्य महाबाहुर्ददाह सर्गदश्च स चास्य कथयामास शबरीं धर्मचारिणीं श्रमणीं धर्मनिपुणाम् अभिगच्छेति राघवम् सोऽभ्यगच्छन् महातेजाः
शबरीं शत्रुसूदनः शबर्या पूजितः सम्यक् रामो दशरथात्मजः पम्बातीरे हनुमदा सङ्गदो वानरेणः हनुमद्वचनाच्चैव सुग्रीवेण समागतः सुग्रीवाय जतः सर्वं शंसद्रामो महाबल आदितस्तद्यथा वृत्तं सीतयाश्च विशेषतः सुग्रीवश्चापितः सर्वं श्रुत्वा रामस्य वानरः चकारसंख्यं रामेण प्रीतश्चैवाग्निसाक्षिकं ततो वानरराजेन कथनं प्रति रामाय वेदितं सर्वं प्रणयाद्दुःखितेन च प्रतिज्ञातं च रामेण तदा वालिवधं प्रति वालिनश्च बलं तत्र कथयामास वानरः सुग्रीवः शङ्कितश्चासीन् नित्यं वीर्येण राघवे राघवप्रत्ययार्थं तु दुन्दुभेगे कायमुत्तमं दर्शयामास सुग्रीवो महापर्वतसन्निभम् उत्स्मयित्वा महाबाहु प्रेक्ष्य चास्ति महाबलं पादाङ्गुष्ठेन चिक्षेप सम्पूर्णं दशयोजनं बिभेदज पुनः सालान् सप्तैकेन महेशुना गिरिं रसातलं चैव जनयन् प्रत्ययं तदा ततः प्रीतमनास्तेन विश्वस्तः स महाकविः किष्किन्धां रामसहितो जगामजगुहां तदा ततो गर्जधरिवरः सुग्रीवो हेमपिङ्गलः तेन नादेन महदा निर्जगामहरीश्वरः अनुमान्य तदा तारां सुग्रीवेण समागतः निजगानज तत्रैनं शरेणेकेन राघवः ततः सुग्रीववचनात् हत्वा वालिनमाहवे सुग्रीवमेव तत्राजे राघवः प्रत्यपादयात् स च सर्वान् समानीय वानरान् वानरर्षभः दिशः प्रस्तावयामास दिदृशुर्जनकात्मजाम् ततो गृध्रस्य वचनात् सम्पादेर्हनुमान् बली शतयोजनविस्तीर्णं कुप्लुवे लवणार्णवं तत्र लङ्कां समासाद्य पुरीं रावणपालिदां तदर्श सीतां ध्यायन्तीमशोकवनिकां गदां निवेदयित्वाभिज्ञानं प्रवर्तिं च निवेद्य च समाश्वास्य च वैदेहीं मर्दयामास तोरणं पञ्चसेनाग्रगान् हत्वा सप्तमन्त्रीसुदानपि शूरमक्षं च निष्कृष्य ग्रहणं समुपागमत् अस्त्रेणोन्मुक्तमात्मानं ज्ञात्वा पैदामहाद्वरात् मर्शयन् राक्षसान् वीरो यन्त्रिणस्तान् यदृच्छयाम् ततो दत्त्वा पुरीं लङ्कामृते सीतां च मैथिलीं रामाय प्रियमाख्यातुं पुनरायान् महाकविः सोऽभिगम्य महात्मानं कृत्वा रामं प्रदक्षिणं न्यवेदयदमेयात्मा पृष्टासीदेति तत्त्वतः ततः सुग्रीवसहितो गत्वा धीरं महोदधेः समुद्रं शोभयामास शरेरादित्यसन्निभैः दर्शयामास चात्मानं समुद्रसरितां पदि समुद्रवचनाच्चैव नलं सेतुमकारयत् तेन गत्वा पुरीं लङ्कां हत्वा रावणमाघवे रामः सीतामनुप्राप्य परां व्रीडामुपागमत् तमुवाच ततो रामः परुषं जनसंसदि अमृष्यमाणा सा सीता विवेशज्वलनं सति ततोऽग्निवचनः सीतां ज्ञात्वा विगतकल्मषां अहो रामसम्प्रहृष्टः पूजितः सर्वदैवतैः कर्मणा तेन महदा त्रैलोक्यं सचराचरं सदेव श्रीगणं दुष्टं राघवस्य महात्मनः अभिषिच्य जलङ्कायां राक्षसेन्द्रं विभीषणं कृतकृत्यस्तदा रामो विज्वरः प्रमुमोदः देवताभ्यो वरं प्राप्य समुद्धाप्य च वानरान् अयोध्यां प्रस्थितो रामः पुष्पकेण सुहृत्कृतः भरद्वाजाश्रमं गत्वा रामः सत्यपराक्रमः
परदस्यान्तिकं रामो हनुमन्तं व्यसर्जयत्। पुनराख्यायिकां जल्पन् सुग्रीवसहितस्तदा पुष्पकं तत्समारोह्य नन्दिग्रामं ययो तदा। नन्दिग्रामे जडां हित्वा भ्रातृभिः सहितो नखः रामं सीतामनुप्राप्य राज्यं पुनरवाप्तवान्। प्रकृष्टमुदितो लोकस्तुष्टः पुष्टः सुधार्मिकः स्थिरामयो ह्यरोगश्च दुर्भिक्षभयवर्जिता। न पुत्रमरणं किञ्चित् द्रक्ष्यन्ति पुरुषाः क्वचित् नारश्च विधवा नित्यं भविष्यन्ति पतिव्रता। न चाग्निजं भयं किञ्चिन्नाप्सु मज्जन्ति जन्तव न वातजं भयं किञ्चिन्नापि ज्वरकृतं तथा। न चाभिषुद्भयं तत्र न तस्करभयं तथा। नगराणि जराश्राणि धनधान्ययुतानि च नित्यं प्रमुदिता सर्वे यथा कृतयुगे तथा। अश्वमेधशतेरिष्ट्वा तथा बहुसुवर्णकैः गवां घोड्ययुधं दत्त्वा ब्रह्मलोकं प्रयास्यति। असङ्ख्येयं धनं दत्त्वा ब्राह्मणेभ्यो महायशाः राजवंशान् शतगुणान् स्थापयिष्यति राघव। चातुर्वर्ण्यं च लोकेऽस्मिन् स्वे स्वे धर्मे नियोक्ष्यति। दशवर्षसहस्राणि दशवर्षशतानि च रामो राज्यमुपासीत्वा ब्रह्मलोकं प्रयास्यति। इदं पवित्रं पावघ्नं पुण्यं वेदेश्च संविदं यः पठेत् रामचरितं सर्वपापैः प्रमुच्यते। एतदाख्यानमायुष्यं पठन् रामायणं नरः स पुत्रपौत्रः सगणः प्रेत्य स्वर्गे महीयते। पठन् द्विजो वा वृषभत्वमीयात् स्याच्छत्रियो भूमिपदत्वमीयात् वाणिज्जनः पुण्यफलत्वमीयात् जनश्च शूद्रो विमहत्वमीयात्। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे श्रीमद् रामायण कथा संक्षेपो नाम प्रथमः सर्गः। हरे राम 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 हरे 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 कृष्ण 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 हरे हरे।